ढूंढकर खबर हटकर। मुंबई महानगरे अद्य प्रभृति समारप्स्यते वैश्विक सामुद्रिक भारत शिखर सम्मेलनम्। प्रधानमंत्री नरेंद्र मोदी करिष्यति उद्घाटनम्। 23,000 कोटि रूप्यकात्मिकानां परियोजनानां भविष्यति शुभारम्भः। नवषष्टितमः राष्ट्रीय चलचित्र पुरस्कार समारोहः अद्य। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः पुरस्कारान् प्रदास्यति। वहीदा रहमान इत्येतस्यै प्रदास्यते दादा साहेब फाल्के पुरस्कारः। नैर्वाचनिकयात्राः सम्बद्धराज्येषु विवृद्धाः। राजस्थाने प्रत्याशिनां नामानि चेतुं कांग्रेस दलस्य केन्द्रीय निर्वाचन समितेः उपवेशनम् अद्य। तत्रैव मध्यप्रदेशे प्रकाशितं भवेत् कांग्रेस दलीयं नैर्वाचनिकं घोषणापत्रम्। विदेशमंत्री डॉक्टर एस जयशंकरः हनोई इत्यत्र वियतनाम प्रधानमन्त्रिणं मिलितवान्। द्विपक्षीय सहयोग संवर्धनाय विविधेषु प्रमुखविषयेषु अभवत् वार्ता। संयुक्त राज्य अमेरिकायाः विदेशमन्त्रिणः ब्लिंकन इत्यस्य अथ इस्राएल देशस्य प्रधानमन्त्रिणः नेतन्याहू इत्यस्य च मिथः उपवेशने वर्तमानस्थितौ चर्चा। गाजा इत्यत्र सहायतां कर्तुं सहमतिः। श्वः जो बाइडेन इत्येषः करिष्यति इस्राएल यात्राम्। आईसीसी क्रिकेट इति विश्वचषक प्रतियोगितायाम् अद्य दक्षिणाफ्रीका नीदरलैंड्स दले भविष्यतः सम्मुखम्। ह्यः ऑस्ट्रेलिया दलेन श्रीलंका दलं 5 स्तोभैः पराजित्य विजयः अधिगतः। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। अद्य प्रभृति मुंबई महानगरे वैश्विक सामुद्रिक भारत शिखर सम्मेलनं समारभेत। सम्मेलनम् एतत् प्रधानमंत्री नरेंद्र मोदी दृश्य श्रव्य तंत्र प्रणालिकया उद्घाटयिष्यति। प्रधानमंत्री भारतीय सामुद्रिकार्थव्यवस्थायै दीर्घकालिकस्य प्रारूपस्य अमृतकाल विजन 2047 इत्येतस्य अनावरणं कुर्यात्। अवधेयं यत् 23,000 कोटितः अपि अधिकमूल्यव्ययस्य परियोजनानाम् उद्देश्यं पोतस्य सुविधा समेधनम् अन्ताराष्ट्रिय सहयोगस्य सौविध्यं च अस्ति। अत्रान्तरे प्रधानमंत्री गुजराते दीनदयाल पोत प्राधिकरणे 500,400 कोट्यधिकमूल्यव्ययेन विकसमानस्य टूना टेकरा ऑल वेदर डीप ड्राफ्ट टर्मिनल इत्येतस्य स्थात्रस्य आधारशिलाम् अपि स्थापयिष्यति। एतेन स्थात्र निर्माणेन अन्ताराष्ट्रिय व्यापार केन्द्रं विकसितं स्यात् इति अनुमीयते। एतत् स्थात्रं पोतानां निरीक्षणं भारत मध्यपूर्व यूरोपीयार्थिक वीथि माध्यमेन भारतीय व्यापाराय प्रवेशद्वारत्वेन कार्यं करिष्यति। अत्र कार्यक्रमे प्रधानमंत्री सामुद्रिक क्षेत्रे वैश्विक राष्ट्रिय सहभागिता संदर्भगतानि 300 सन्धिपत्राणि अपि समर्पयिष्यति। देशस्य बृहत्तमे सामुद्रिक कार्यक्रमे अत्र यूरोप, आफ्रिका, दक्षिण अमेरिका, मध्यएशिया, मध्यपूर्वैशिया बिम्स्टेक क्षेत्रगतानां देशानां प्रतिनिधयः प्रतिभागितां करिष्यन्ति। सममेव अत्र जगतः वैश्विकस्तरीयाः कार्यकारी प्रमुखाः, व्यापारिक नेतारः, निवेशकाः, अधिकारिणः, अन्ये हितधारकाः च सहभागितां समाचरिष्यन्ति। प्रधानमंत्री नरेंद्र मोदी ह्यः गूगल समवायस्य मुख्य कार्यकारी अधिकारिणा सुंदर पिचाई इत्यनेन सह संभाषितवान्। संभाषणक्रमे भारते इलेक्ट्रॉनिक्स इत्येतेषां विनिर्माण पारिस्थितिकी तंत्रस्य विस्तारे चर्चा अभवत्। प्रधानमंत्री भारते क्रोमबुक इत्यस्य निर्माणाय HP समवायेन सह गूगल समवायस्य सहभागितां प्रशंसितवान्। अथ उक्तवान् यत् तत्र 100 भाषासु समारब्धः पदक्रमः उत्तमः अस्ति।
AI इति कृत्रिमबुद्धिमत्तां भारतीयभाषासु उपलब्धां कारयितुं प्रयासान् अपि सः प्रोत्साहितवान्। एतदतिरिच्य प्रधानमन्त्री गान्धीनगरे वैश्विक फिन्टेक् सञ्चालनकेन्द्रम् उद्घाटयितुं गूगल समवायस्य योजनायाः स्वागतं कृतवान्। तत्रैव सुन्दरः पिचाई इत्येषः अपि UPI इत्यस्य लाभं स्वीकृत्य भारते वित्तसमावेशने परिष्कारपराणां गूगल समवायस्य योजनानां विवरणं प्रस्तुतवान्। पिचाई इत्येषः भारतस्य विकासे योगदानाय गूगल समवायस्य प्रतिबद्धताम् अपि सबलं प्रतिपादितवान्। प्रधानमन्त्री गूगल समवायम् AI इति शिखरसम्मेलने सहभागं कर्तुं वैश्विकसहयोगाय च आमन्त्रितवान्। अवधातव्यं यत् AI इति शिखरसम्मेलनम् ऐषमः डिसेम्बर् मासे नवदिल्ल्यां भारताध्यक्षतायाम् आयोजयिष्यते इति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य नवदिल्ल्यां नवषष्टितम राष्ट्रियचलच्चित्रपुरस्कारान् प्रदास्यति। सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः समारोहे मुख्यातिथिरूपेण उपस्थास्यति। एतस्मिन् वर्षे 31 फीचर फिल्म्स इति वर्गे 24 नॉन फीचर फिल्म्स इति चलच्चित्रश्रेणीषु पुरस्काराः प्रदास्यन्ते। समारोहे प्रसिद्धाभिनेत्री वहीदा रहमानः दादा साहेब फाल्के इति सम्मानेन सम्मानयिष्यते। R माधवन इत्यनेन निर्देशितं रॉकेट्री द नाम्बी इफेक्ट इत्येतत् 21 वर्षाय सर्वोत्कृष्टं चलच्चित्रं घोषितं गतम्। तावत् अल्लू अर्जुन इत्येतस्मै पुष्पा द राइज इत्येतस्मै चलच्चित्राय श्रेष्ठाभिनेतृत्वेन पुरस्कारः प्रदास्यते। अत्र क्रमे आलिया भट्टः गंगूबाई काठियावाड़ी कृतिसेननः च मिमी इति चलच्चित्राय श्रेष्ठाभिनेतृत्वेन सम्मानयिष्यते। पल्लवी जोशी कश्मीर फाइल्स इति चलच्चित्राय श्रेष्ठ सहायकाभिनेतृत्वेन अथ पंकजः त्रिपाठी मिमी इति चलच्चित्राय श्रेष्ठ सहायकाभिनेतृत्वेन पुरस्कारः प्रदास्यते। RRR इत्येतत् श्रेष्ठ मनोरंजन प्रदानात्मकं सर्वाधिकं लोकप्रियं चलच्चित्रं घोषितं गतम्। तत्रैव विवेकाग्निहोत्री निर्देशितं राष्ट्रैकता विषये निर्मितं काश्मीर फाइल्स इत्येतत् चलच्चित्रं श्रेष्ठ चलच्चित्रस्य नरगिसदत्त पुरस्कारेण प्रदास्यते। शीर्षन्यायालयः अद्य समलैंगिकविवाहप्रकरणे निजनिर्णयं श्रावयेत्। अत्र प्रकरणे 10 दिनानि यावत् अनुक्रमं वादश्रवणानन्तरं शीर्षन्यायालयेन मे मासस्य 11 दिनाङ्के स्वीयनिर्णयः सुरक्षितं स्थापितः आसीत्। ध्येयं यत् शीर्षन्यायालयेन एतेन प्रकरणेन सम्बद्धाः 20 याचिकाः पञ्जीकृताः आसन्, यत्र समलैंगिकविवाहाय वैधानिकमान्यता प्रदानपरा अध्यर्थना कृता आसीत्। नवरात्रेः आरम्भेण सममेव कांग्रेस दलपक्षतः नैर्वाचनिकराज्येषु प्रत्याशिनां सूचीप्रकाशनक्रमः समारब्धः। दिनद्वयपूर्वमेव कांग्रेस दलेन मध्यप्रदेश तेलंगाना राज्ययोः प्रत्याशिनां घोषणा कृता आसीत्। मध्यप्रदेशे विधानसभा निर्वाचनमुद्दिश्य कांग्रेस दलम् अद्य स्वीयं घोषणापत्रं प्रकाशयेत्। अत्र घोषणापत्रे मतदातॄन् आकृष्टुम् अनेकाः घोषणाः भविष्यन्ति इति मन्यते। दलेन स्वीयाय घोषणापत्राय वचनपत्र नाम प्रदत्तम् अस्ति। सूच्यते यत् एतस्मिन् वचनपत्रे विभिन्नेभ्यः वर्गेभ्यः सौविध्यप्रदानाय प्रयासः करिष्यते। अवधेयं यत् मध्यप्रदेशे विधानसभा निर्वाचनाय 30,200 आसनानि सन्ति, यत्र नवम्बर मासस्य 17 दिनाङ्के मतदानम् आयोजयिष्यते। अधुना समयः अल्पविरामस्य। विरामानन्तरं पुनः मिलामः DD न्यूज़ वाहिन्यामेव। मैं क्या जी सब जानते हैं, जहां दिखे मारियो, अपना समझ के खा लियो। विरामस्य अनन्तरं पुनरेकवारं स्वागतम्। वियतनाम देशस्य 4 दिनात्मकीं यात्रामुद्दिश्य गतः विदेशमन्त्री डॉ एस जयशंकरः हनोई इत्यत्र वियतनाम प्रधानमन्त्रिणं मिलितवान्। तत्र द्विपक्षीय सहयोग संवर्धनाय विविधेषु प्रमुखविषयेषु वार्ता अभवत्। वार्तावधौ देशयोः मध्ये व्यापारोर्जा रक्षा सामुद्रिक सुरक्षादिषु विषयेषु विशेषतः चर्चा अभवत्।
इतः पूर्वं जयशङ्करः वियतनामस्य स्वकीयसमकक्षं बुई थानाः सोन् इत्यमुं सम्मिल्य सहयोगसमेधनक्षेत्रेषु सविस्तरं चर्चां कृतवान् आसीत्। उभौ नेतारौ दक्षिणचीनसागरं समेत्य हिन्दप्रशान्तक्षेत्रस्य सहयोगसमेधने सहमतिं प्रकटितवन्तौ। भारत बोध श्रृंखलायां भारतीय ज्ञान परंपरा इति विषयम् अवलंब्य दिल्ली विश्वविद्यालयस्य CPDHE इत्येतेन विभागेन आयोज्यमानः अस्ति 6 दिवसीयः प्रशिक्षणकार्यक्रमः। एतस्य प्रशिक्षणकार्यक्रमस्य आयोजनम् अक्टोबर मासस्य 16 दिनाङ्कात् 21 दिनाङ्कं यावत् क्रियते। भारतीय ज्ञान परंपरा क्रमे प्रस्तुत कार्यक्रमे भारतस्य विभिन्नेभ्यः शैक्षणिकसंस्थानेभ्यः 200 प्राध्यापकाः भागं गृह्णन्ति। राष्ट्रीय शिक्षा नीत्यनुसारं समस्त भारतीय भाषाणां मातृभाषाणां सांस्कृतिक ज्ञानस्य च प्रोत्साहनं करणीयम् इति। यतः भारतीय ज्ञान परंपरा विभागस्य प्रमुखम् उद्देश्यं स्वीयानुभवैः अवलोकनैः अनुसन्धानैः च ज्ञान विज्ञान जीवन दर्शनानाम् उज्जीवनम् अस्ति। कार्यक्रममाध्यमेन एवं विधायाः मेधायाः रूपरेखा निर्मास्यते, या हि वैज्ञानिकस्य आध्यात्मिकस्य च चिन्तनस्य पारस्परिक सामञ्जस्येन समाजाय नवीन दिशा प्रदानं कुर्यात्। एतस्मिन् कार्यक्रमे उद्घाटनसत्रे तावत् अतिथिरूपेण पद्मभूषण सम्मानितः प्रोफेसर कपिल कपूरः, भारतीय शिक्षण मण्डलस्य उपाध्यक्षः डॉक्टर उमाशंकरः पचौरी, भारतीय ज्ञान परंपरा विभागस्य राष्ट्रीय संयोजकः प्रोफेसर S मूर्तिः, प्रोफेसर गीता सिंहः, डॉक्टर सौरभः अन्ये च गणमान्याः उपस्थिताः आसन्। अवधातव्यं यत् कार्यक्रमस्य प्रसारणं दिल्ली विश्वविद्यालयस्य आधिकारिकेण अन्तर्जालफलकमाध्यमेन यूट्यूब इत्येतद्वारा चापि उपलब्धं भवेत्। सूचना प्रसारण मंत्री अनुराग सिंह ठाकुरः गतदिने हिमाचल प्रदेशस्य हमीरपुर क्षेत्रे मेरी माटी मेरा देश इत्यभियान संबद्धे कार्यक्रमे संबोधनं कृतवान्। उपस्थितान् छात्रान्, यूनः, स्थानीय जनताः च संबोधयन् सः अभियानं प्रशंसितवान्। पत्रकारैः सह संवादं कुर्वन् अनुराग ठाकुरः उक्तवान् यत् मेरी माटी मेरा देश इति अभियानं हुतात्मभ्यः वीरेभ्यः च नमस्कर्तुम् अवसररूपम् अस्ति इति। अनुराग ठाकुरः तत्रैव महिला आरक्षण विषये उक्तवान् यत् कांग्रेस दलेन महिलाभ्यः आरक्षणं नैव प्रदत्तं। तत्रैव मोदी प्रशासनेन एतत् सम्बद्धः विधिः अपि निर्मितः अस्ति। राजनीतिक दल ने 75 साल से 60 साल उन्होंने राज किया हो और महिला आरक्षण बिल कभी मंजूर ना करवाया हो और वहां पे भी गुमराह किया। 10 साल इनकी सत्ता रही, 2004 से 14 तक। सांप सूंघ गया था क्या मजबूरी थी? क्यों नहीं किया पास? मोदी जी लाए भी, रिकॉर्ड मतों से पूरा भी करवाया और बताया भी कि इसकी प्रक्रिया क्या है, कैसे डिलिमिटेशन प्रोसेस होगा, कैसे सेंसस होगा और इसको लागू किया जाएगा। बेल्जियम देशस्य ब्रसेल्स नगरे गतरात्रौ दुरापादिते गोलिकाप्रहारे स्वीडन देशस्य नागरिकद्वयं मृत्युम् उपगतम्। एकः अन्यः नागरिकः च व्रणितः जातः। आरक्षिबलेन दुर्घटनास्थलं सम्प्राप्य निकटस्थं क्षेत्रं नियन्त्रितम्। सन्दिग्धः आक्रमणकर्ता आत्मानं इस्लामिक स्टेट इत्येतस्य सदस्यत्वेन घोषयन् एकं दृश्यश्रव्यविज्ञापनं प्रकाशितवान् अस्ति। बेल्जियम स्वीडन देशयोः मध्ये पदकन्दुकस्पर्धायाः समारम्भात् प्राक् दुरापादितात् गोलिकाप्रहारात् अनन्तरं सन्दिग्धः घटनास्थानात् पलायितः। आरक्षिबलेन तावत् सन्दिग्धस्य अन्वेषणाय अभियानं समारब्धमस्ति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।